ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Sriman Narayaneeyam Dashakam 18 Shloka 2. पापः अपि पापोऽपि क्षितितलपालनाय वेनः पापोऽपि क्षितितलपालनाय वेनः पापोऽपि क्षितितलपालनाय वेनः परोध्यैः उपनिहितः कठोरवीर्यः परोध्यैरुपनिहितः कठोरवीर्यः परोध्यैरुपनिहितः कठोरवीर्यः पापोऽपि क्षितितलपालनाय वेनः परोध्यैरुपनिहितः कठोरवीर्यः पापोऽपि क्षितितलपालनाय वेनः परोध्यैरुपनिहितः कठोरवीर्यः। सर्वेभ्यः निजबलम् एव सर्वेभ्यो निजबलमेव सम्प्रशंसन् सर्वेभ्यो निजबलमेव सम्प्रशंसन् सर्वेभ्यो निजबलमेव सम्प्रशंसन्। भूचक्रे तव यजनानि अयं न्यरौत्सीत् तव यजनानि अयं न्यरौत्सीत् तव यजनान्ययं न्यरौत्सीत् तव यजनान्ययं न्यरौत्सीत् तव यजनान्ययं न्यरौत्सीत्। भूचक्रे तव यजनान्ययं न्यरौत्सीत् भूचक्रे तव यजनान्ययं न्यरौत्सीत्। सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत् सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत्। पापोऽपि क्षितितलपालनाय वेनः परोध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत्। पापोऽपि क्षितितलपालनाय वेनः पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत्। पापोऽपि क्षितितलपालनाय वेनः पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत्। पापोऽपि क्षितितलपालनाय वेनः पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत्। पापोऽपि क्षितितलपालनाय वेनः पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत्।